संस्कृत परिवार सम्मानं वर्षं 25-अधिक-द्विसहस्रतमवर्षस्य अयं पुरस्कारः सादरं श्री निकेश भाई रावल एवं तस्य परिवाराय सादरम् अयं पुरस्कारः समर्प्यते। वयं साक्षात् चलचित्रमाध्यमेन अस्य संस्कृत परिवारस्य जीवनयात्रां पश्यामः, परिचयं प्राप्नुमः। श्री निकेश कुमार रावलः तथा च तस्य परिवारः एतादृशः कुटुम्बः अस्ति यत्र संस्कृतभाषायाः प्रचार प्रसारार्थं संवर्धनार्थं च जीवनं समर्पितमस्ति। श्री निकेश कुमारः, तस्य पत्नी शोभाबेन, पुत्रौ कुन्दनः जयदेवश्च तथा तस्य तिस्रः भगिन्यः सर्वेषां दैनन्दिनव्यवहारे संस्कृतभाषैव प्रचलति। एतत् समाजस्य कृते आदर्शः संस्कृतपरिवारः इत्यस्य विशिष्टम् उदाहरणमस्ति। श्री निकेश कुमारः मोरथलगोडिया प्राथमिकविद्यालये शिक्षकः अस्ति। तथा च विगत 2 दशकात् संस्कृतभारत्याः कार्यकर्तृरूपेण संस्कृतामृतं जनसामान्यपर्यन्तं प्रापयन् अस्ति। तस्य कार्यदक्षतायाः निष्ठायाश्च फलस्वरूपेण सः इदानीं मेहसाणा विभागसंयोजकः इति महत्त्वपूर्णं दायित्वं निर्वहति। अद्यावधि दम्पती मिलित्वा 80 संस्कृतसम्भाषणशिबिराणां सफलम् आयोजनं सञ्चालनं च कृतवन्तौ। एतदतिरिक्तम् एषः महोदयः शासने SRG पदे कार्यरतः अस्ति। तथैव संस्कृत आवासीयवर्गेषु शिक्षकत्वेन तथा च प्रशिक्षणवर्गेषु विशेषज्ञत्वेन मार्गदर्शनमपि करोति। प्रतिवर्षं सः विविधासु शैक्षणिकसंस्थासु संस्कृतसम्भाषणशिबिराणि, संस्कृतप्रदर्शन्यः, संस्कृतबालकेन्द्राणि च आयोज्य संस्कृतभाषां लोकभोग्यां कर्तुं निरन्तरं प्रयत्नशीलः अस्ति। केवलम् एतावदेव न, अपितु 6ष्ठ-8मकक्षापर्यन्तानां संस्कृतप्रश्नपत्राणां लेखनकार्येऽपि तस्य महत्त्वपूर्णं योगदानम् अस्ति। तथा च कोरोनाकाले दूरवर्तिशिक्षणस्य अन्तर्गतं 20 प्रत्यक्षसंस्कृतसम्भाषणपाठैः विद्यार्थिभ्यः संस्कृतज्ञानं प्रदत्तवान्। अद्य संस्कृत साहित्य अकादमी गांधीनगरम् अहर्निशं संस्कृत संभाषणरताय श्री निकेश कुमार महोदयाय तथा च तस्य परिवाराय 25-20-तमवर्षस्य संस्कृत कुटुंब सम्मानं समर्प्य अत्यन्तं हर्षम् अनुभवति। वयं सर्वे करतलनादेन एतस्य सम्मानस्य अभिवादनं कुर्मः। श्री निकेश भाई रावल तथा समस्त परिवारः अत्र आह्वयते। मित्राणि, चिन्तयन्तु, संस्कृत भारत्याः कीदृशाः कार्यकर्तारः सन्ति। यत्र एकजनः संस्कृतं न वदन्ति, समस्त परिवारः संस्कृतमय परिवारः वर्तते। वयं पुनः पुनः भूयो भूयो करतलनादेन एतादृशानां परिवाराणां सम्मानं कुर्मः। जयतो जयतो, वदतो वदतो, जयतो जयतो, वदतो वदतो। अस्माकं जयघोषः एव एतादृशानां परिवाराणाम् उत्साहवर्धनं करोति।